अद्य 47तमं दशकम् उलूखलबन्धनम् इत्यस्ति। एतस्य पठनम् अद्य कुर्मः। उलूखलशब्दस्य अर्थः पिष्टादीनां पेषणार्थं या शिला उपयुज्यते। तत्र अधः एका शिला भवति, उपरि एका शिला भवति। अधः विद्यमाना शिला तादृशी किञ्चित् अतीव भारवती भवति, सामर्थ्यम् अधिकं भवति, तादृशम् उलूखलम् इति कथ्यते। उलूखले कृष्णस्य बन्धनं क्रियते। सा कथा अत्र वर्णिता अस्ति। एकदा दधिविमाथकारिणीं मातरं समुपेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ इति प्रथमः श्लोकः अस्ति। एकदा दधिविमाथकारिणीं मातरं समुपेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कम् एत्य पपिवान् पयोधरौ इति पदविभागः। एकदा कृष्णस्य एषा माता यशोदा दधिविमाथं कुर्वती आसीत्। विमाथः मथनमेव, दधिमथनं कुर्वती आसीत्। दधिमथनं कृत्वा नवनीतनिष्पादनं सर्वं कुर्वन्ति गोप्यः। तथैव एषा यशोदा दधिविमाथं कुर्वती आसीत्, दधिमथनं कुर्वती आसीत्। एवं कुर्वतीं यशोदां दधिविमाथकारिणीं मातरं भवान्, नाम कविः कृष्णम् उद्दिश्य वदन्नस्ति, भवान् तां समुपेदिवान्, सम्प्राप्तवान्, तस्याः समीपं भवान् आगतवान्, गतवान्। यशोदा दधिमथनं कुर्वती आसीत्, तदा भवान् तस्याः समीपं प्राप्तवान्, आगतवान्। स्तन्यलोलुपतया निवारयन्, कृष्णस्य इदानीं स्तन्यविषये, क्षीरस्य विषये तस्य महती लोलुपता अस्ति, अपेक्षा अस्ति। तदर्थं सः किं कृतवान् इति चेत् मातरं निवारितवान्। कस्मात् निवारितवान् इति चेत् सा यत् कार्यं कुर्वती आसीत्, दधिमथनरूपं कार्यं कुर्वती आसीत्, तस्मात् कार्यात् तं निवारयन् अङ्कम् एत्य, तस्याः अङ्कम् आरुह्य, तदनन्तरं सः पयोधरौ पपिवान्, तस्याः स्तनौ सः पीतवान्, क्षीरं पीतवान्। यशोदां समीपं गत्वा सः तस्याः समीपं गत्वा तस्याः अङ्कमारुह्य, सा यत् कार्यं कुर्वती आसीत् तस्मात् कार्यात् तां निवारयन् अनन्तरमेषः पयोधरौ नाम स्तनौ पीतवान्। अन्वयः अस्ति, एकदा दधिविमाथकारिणीं मातरं भवान् समुपेदिवान्, सम्प्राप्तवान्, स्तन्यलोलुपतया निवारयन्, निवारयन् नाम तस्मात् कार्यात् तां निवारयन् अङ्कम् एत्य पयोधरौ पपिवान्। अत्र एकः विशेषः अस्ति। प्रथमपङ्क्तौ समुपेदिवान् इति शब्दः प्रयुक्तः अस्ति, द्वितीयपङ्क्तौ पपिवान् इति शब्दः प्रयुक्तः अस्ति। एषः शब्दः क्रियां वदति, किन्तु लकाररूपं न, क्वसु प्रत्ययान्तं रूपम्। क्वसुः इति कश्चन प्रत्ययः अस्ति। वयं जानीमः शत्रु इति कश्चन प्रत्ययः अस्ति। लट् लकारार्थे शत्रुप्रयोगस्य प्रयोगः क्रियते। गच्छति इत्यर्थे गच्छन् इति प्रयोगः क्रियते। एवमेव भूतकालार्थे क्वसु प्रत्ययस्य प्रयोगः क्रियते। तत्र समुपेदिवान्, सामान्यतः अस्माकं भ्रमः भवति, गतवान्,
दृष्टवान् इति तव तु प्रत्ययान्तरूपमिव भ्रमः भवति न, किन्तु एषः क्वसु प्रत्ययान्तस्य प्रयोगः अस्ति। एवमेव पपिवान् इत्यत्रापि क्वसु प्रत्ययान्तं रूपम् एतत्। अर्थस्तु सः एव, समुपेदिवान् नाम सम्प्राप्तवान्, इणगतौ धातुः, सम् उप इति उपसर्गद्वयमस्ति, तदनन्तरम् इणगतौ धातोः क्वसु प्रत्ययान्तः समुपेदिवान् इति रूपम्। एवमेव पपिवान् इत्यत्रापि पा धातुः, तस्य धातोः क्वसु प्रत्ययः, तदा पपिवान् इति रूपं भवति। पीतवान् इत्येव अर्थः भूतकालार्थे। अतः मातरं सम्प्राप्तवान् पयोधरञ्च पीतवान् इति एतस्य श्लोकस्य अर्थः। विशेषतया क्वसु प्रत्ययान्तरूपं तु स्मर्तव्यम्। विशेषः कः इति चेत् अगच्छत् इति वदामः चेत् तद् लकाररूपं भवति, तिङन्तं भवति। तस्मिन् अर्थे गतवान् इति वदामश्चेत् तदपि क्रियां सूचयति, किन्तु सः लट् लकाररूपं नास्ति, तिङन्तं नास्ति, तत्तु सुबन्तं भवति। गतवान्, गतवन्तौ, गतवन्तः इति तव तु प्रत्ययान्तरूपाणि भवन्ति। एवमेव पपिवान्, पपिवन्तौ, पपिवन्तः इति रूपाणि भवन्ति। अतः एषः सुबन्तशब्दः, एतत् स्मर्तव्यम्। अग्रिमः श्लोकः अस्ति, अर्धपीतकुचकुड्मले त्वयि स्निग्धः समधुराननाम्बुजे दुग्धमीशदहने परिस्रुतं धर्तुमाशु जननी जगामते। अर्धपीतकुचकुड्मले त्वयि स्निग्धः समधुराननाम्बुजे दुग्धम् ईश दहने परिस्रुतं धर्तुम् आशु जननी जगाम ते। कृष्णः यशोदायाः अङ्कमारुह्य दुग्धं पातुम् आरब्धवान्। अर्धमेव सः पीतवान् आसीत्। अर्धपीतकुचकुड्मले, कुचकुड्मलं कोरकसदृशं, तदर्थम् अर्धपीतकुचकुड्मलं, कुड्मलं कोरकं, तद् कुचस्य उपमारूपेण वदति, अतः तद् अर्धपीतम् आसीत्। अर्धपीतकुचकुड्मले त्वयि, त्वं यदा तस्याः कुचकुड्मलम् अर्धं पीतवान् आसीत् तदा स्निग्धः समधुराननाम्बुजे, अर्धं पीत्वा भवान् स्निग्धं हासं कृतवान्, अत्यन्तं सुन्दरं हासं कृतवान्। भवतः आननाम्बुजे, मुखकमले स्निग्धः हासः दृष्टः अभवत्। अर्धं स्तन्यं पीतवान्, तन्मध्ये मातुः मुखं दृष्टवान्, भगवतः कृष्णस्य मुखे स्निग्धः हासः प्रकाशितः अभवत्। तावता दग्धमीशदहने परिस्रुतं धर्तुमाशु जननी जगामते। गृहिणी अस्ति यशोदा, सा बहूनि कार्याणि युगपत् करोति। गृहिण्यः पाकशालायां युगपतेव अनेक कार्याणि कुर्वन्त्यः भवन्ति। तथा एषा यशोदा एकत्र चुल्लेः उपरि दुग्धम् उष्णीकर्तुं स्थापितवती आसीत्। तथैव अत्र आगत्य दधिमथनं कुर्वती आसीत्। मध्ये गत्वा द्रष्टव्यमिति तस्याः मनसि अस्ति एव, किन्तु किं जातम् इति चेत् दुग्धं दातुं सा उद्युक्ता अभवत् इति कारणतः चुल्लिमध्ये यत् दुग्धं स्थापितमासीत् तद् प्रायः तया विस्मृतं स्यात्। तदा तद् दुग्धं यदस्ति तत् दहने नाम अग्नौ तत् परिसृतम् अभवत्। अग्नौ अग्रे गत्वा पतितम् अभवत्, परिसृतं, श्रवणं जातमस्ति। अतः दुग्धं दहने परिसृतम् अभवत्। इदानीं पतति, किञ्चित् पतितं, प्रायः पतति चेत् अनुक्षणं गन्धोऽपि आगच्छति, शब्दोऽपि भवति। अतः यशोदा तद् ज्ञातवती।
अनुक्षणं तद् धर्तुं ग्रहीतुं प्रायः तत् पात्रम् अन्यत्र स्थापयितुं धर्तुं सा जगाम, अनुक्षणम् आशु जगाम, वेगेन गतवती। कृष्णम् अङ्के सा धृतवती आसीत्, प्रायः कृष्णं सा भूमौ निधाय झटिति तत्र गतवती। कुत्र गतवती? चुल्लिसमीपं, दहनसमीपं गतवती। दहनं नाम अग्निः, अग्नेः समीपं सा गतवती। कथं गतवती? आशु गतवती, वेगेन गतवती। तर्हि कविः वदन् अस्ति, हे ईश, दुग्धमीश, ईश इति सम्बोधनं, हे ईशा त्वयि अर्धपीतकुचकुड्मले स्निग्धहासमधुराननाम्बुजे सति। त्वं यदा कुचकुड्मलम् अर्धं पीतवान्, तथैव भवतः मुखकमले आननाम्बुजे स्निग्धहासः दृष्टः अभवत्, तदा त्वयि एवं जाते सति सा जननी, ते जननी, तव माता यशोदा दहने परिसृतं दुग्धं धर्तुम्, अग्नौ यत् परिसृतमासीत्, पतितमासीत् बहिरागत्य, तादृशं क्षीरं ग्रहीतुं, क्षीरं ग्रहीतुं नाम क्षीरपात्रं ग्रहीतुम् इति अर्थः ग्रहीतव्यः। तद् धर्तुं सा आशु जगाम, वेगेन तत् स्थानं प्रति सा गतवती अस्ति। तो गृहिण्याः कार्यस्य व्यस्तता अत्र प्रदर्शिता अस्ति। एकत्र दुग्धं स्थापितवती अस्ति, अन्यत्र दधिमथनं कुर्वती अस्ति, तन्मध्ये बालस्य पर्यवेक्षणमपि करणीयमस्ति। तानि कार्याणि यशोदा कुर्वती अस्ति। अग्रिमः श्लोकः अस्ति, सामिपीतरसभङ्गसङ्गत क्रोधभारपरिपूतचेतसा मन्थदण्डमुपगृह्य पाटितं हन्त देवदधिभाजनं त्वया। सामिपीतरसभङ्गसङ्गत क्रोधभारपरिपूतचेतसा इति एकः एव दीर्घः शब्दः। मन्थदण्डम् उपगृह्य पाटितं हन्त देव दधिभाजनं त्वया। माता क्षीरं पिबन्तं शिशुं तत्रैव भूमौ संस्थाप्य पाकशालां प्रति धावितवती। किमर्थम्? अग्नौ परिसृतं दुग्धं धर्तुं सा गतवती अस्ति। यदि माता एवं करोति, शिशोः कोपः न भवेत् किम्? अतः अस्य शिशोः कृष्णस्य महान् कोपः आगतः। किमर्थमिति चेत् सः पूर्णं दुग्धं न पीतवान् आसीत्। अर्धपीतकुचकुड्मले इति पूर्वतनश्लोके उक्तमस्ति, अर्धमेव पीतवान् आसीत्। अतः इदानीं वदति सामीपीतरसभङ्गसङ्गतक्रोधः। कृष्णेन दुग्धं सामीपीतमस्ति। सामी शब्दस्य अर्धम् इत्यर्थः। सामीपीतम्, अर्धं पीतमस्ति। किम् अर्धं पीतमस्ति? रसः। अत्र रसशब्दस्य दुग्धम् इत्यर्थः। सामीपीतरसः यः अस्ति, तस्य मध्ये भङ्गः अभवत् इति कारणतः तस्य क्रोधः सङ्गतः, आगतः, उत्पन्नः अभवत्। क्षीरपानं मध्ये एव स्थगितम् इति तस्य मनसि क्रोधः सङ्गतः अभवत्। तादृशस्य क्रोधस्य भारेण तस्य चेतः परिपूतमासीत्। परिपूतं नाम आविष्टं, पूर्णमासीत्। तस्य चेतः, मनः यदस्ति तत् कोपेन पूर्णम् अभवत्। किमर्थं कोपः इति चेत् दुग्धं सामीपीतमस्ति, अर्धमेव पीतमस्ति इति कारणतः मध्ये रसभङ्गः जातः। तस्मात् कारणात् तस्य चेतः इदानीं क्रोधेन आविष्टम् अस्ति। तादृशेन त्वया किं कृतं? कविः गुरुवायूरप्पन् देवम् उद्दिश्य वदन् अस्ति, त्वया किं कृतम् इति चेत्
मन्थदण्डमुपगृह्य दधिभाजनं पाठितम्। इदानीं दधिपात्रं तत्रैव आसीत् खलु, दधिमथनं कुर्वती आसीत्, मथनं क्रियमाणमस्ति। कृष्णः किं कृतवान् इति चेत् मन्थदण्डः, मन्थानः इत्युच्यते। मन्थनं येन दण्डेन क्रियते सः मन्थानदण्डः, स एव मन्थदण्डः। मन्थदण्डं स्वीकृत्य दधिभाजनं, दधिपात्रं यदस्ति तत् पात्रं त्वया पाटितं, भग्नं कृतमस्ति। प्रायः मृत्तिकया निर्मितः घटः स्यात्, तं घटं भवान् किं कृतवान्? पातितवान्। शिशोः कृष्णस्य कोपः आगतः, अतः सः मन्थदण्डं स्वीकृत्य दधिपात्रमेव भग्नं कृतवान्। त्वया एवं कृतं वदति कविः। सामीपीतरसभङ्गसङ्गतक्रोधभारपरिपूर्णचेतसा। सामीपीतम् अर्धपीतं, तेन यः रसभङ्गः जातः, दुग्धस्य पाने यः भङ्गः जातः, तेन सङ्गतेन आगतेन क्रोधः, क्रोधेन क्रोधस्य भारेण परिपूतचेतसा, अत्र आविष्टचेतसा, क्रोधाविष्टचेतसा त्वया मन्थदण्डम् उपगृह्य, मन्थानदण्डं गृहीत्वा दधिभाजनं पाठितं। हा हन्त भवता एवं कृतं, दधिभाजनं पाठितं, भग्नं कृतम् इति अस्य श्लोकस्य अन्वयः अर्थश्च। ततः अग्रिमः श्लोकः। उच्चलध्वनितमुच्चकैस्तदा सन्निवेश्य जननी समादृता विसरवद्ददर्शसा सद्य एव दधि विस्तृतं क्षितौ। उच्चलध्वनितम् उच्चकैः तदा सन्निशम्य जननी समादृता त्वद्यशोर्विसरवद्ददर्श। त्वद्यशो विसर, अत्र रेफः नावश्यकः इति चिन्तयामि। त्वद्यशो विसरवत् ददर्श, सा सद्यः एव दधि विस्तृतं क्षितौ। कृष्णः मन्थानदण्डं स्वीकृत्य दधिभाजनं पाठितवान् अस्ति। तत् मृत्तिकायाः घटः इति कारणतः पाठनेन शब्दः जातः। कीदृशः शब्दः जातः इति चेत् उच्चलध्वनिः, महान् ध्वनिः उत्पन्नः। सः ध्वनिः उच्चलति, उच्चैः भवति, बहिरागतः ध्वनिः उच्चलध्वनिः अस्ति। तद्ध्वनितम् अभवत्, तच्च ध्वनितम् उच्चकैः अभवत्। उच्चैः एव उच्चकैः, उच्चकैः ध्वनितम् अभवत्। तद्ध्वनितं ततः उच्चलत् जातं, बहिरागतम्, उच्चलति, उच्चलध्वनितम् अभवत्। तद् कथम् अभवत् इति चेत् उच्चैः अभवत्, महान् शब्दः जातः। एषा यशोदा चुल्लेः समीपं पाकशालां गतवती अस्ति, किन्तु अत्र यत् कृष्णेन कार्यं कृतमस्ति तस्मात् कारणात् जातः उच्चैः शब्दः तया श्रुतः अभवत्, ध्वनिः श्रुतः अभवत्। अतः तं ध्वनिं सन्निशम्य, श्रुत्वा, निशम्य, सम् इति उपसर्गः, सन्निशम्य सा जननी समादृता, सा वेगेन धावन्ती अत्र आगतवती अभवत्। समादृता, वेगेन धावन्ती आगतवती। अत्र पश्यति किमस्ति इति चेत् दधि विस्तृतम् अस्ति। दधि, पात्रात् बहिरागतं दधि यदस्ति
तद् सर्वत्र विस्तृतं व्याप्तम् अस्ति, अग्रे अग्रे गच्छत् अस्ति, पतत् अस्ति, पतितमस्ति, पतितं दधि अग्रे अग्रे विस्तृतरूपेण गच्छत् अस्ति। अत्र कविः एकाम् उपमां दर्शयति। त्वद्यशो विसरवत् विस्तृतं दधि। अत्र त्वद्यशो विसरवत्, रेफः यः अस्ति सः रेफः नावश्यकः, मुद्रणदोषः। त्वद्यशो विसरवत्, कृष्णम् उद्दिश्य वदन् अस्ति तस्य दध्नः विसरः नाम अग्रे गमनं विस्तारी भवति किल, तद् कथम् आसीत् इति चेत् त्वद्यशोवत् विसरति स्म। भगवतः कृष्णस्य यशः नन्दगोकुलात् क्रमशः क्रमशः अग्रे अग्रे विसरति स्म, प्रसरति स्म, अग्रे गच्छति स्म। यथा भवतः यशः विसरति तद्वदेव दधि अपि यत्र पतितं तस्मात् स्थानात् अग्रे अग्रे विसरत् आसीत्। अतः त्वद्यशोवत् विसरत् यदस्ति दधि विस्तृतं, दध्नः विस्तारं विस्तरज्जायमानमस्ति तादृशं दधि सा ददर्श। कुत्र इति चेत् क्षितौ भूमौ, भूमौ पतित्वा अग्रे अग्रे गच्छत् तत् दधि सा दृष्टवती। कदा? सद्यः एव, झटिति एव सा दृष्टवती। उच्चलध्वनितं, यस्मात् ध्वनिः उच्चलति बहिरागच्छति तादृशम् उच्चलध्वनितं। तद् कीदृशम्? उच्चकैः, उच्चैः क्रियमाणं तादृशम् उच्चलध्वनितं सन्निशम्य श्रुत्वा जननी नाम कृष्णस्य जननी, भवतः जननी यशोदा समादृता अभवत्, झटिति धावन्ती आगतवती अभवत्। अनन्तरं सद्यः एव आगता सा झटिति एव क्षितौ भूमौ त्वद्यशो विसरवत् दधि विस्तृतं। त्वद्यशो विसरवत्, तव कीर्तेः यशसः विसरः नाम प्रसरः यथा भवति तादृशं विस्तृतं दधि, तथा व्याप्तं दधि यदस्ति तद् सा ददर्श दृष्टवती। कवेः उपमादानं भगवतः कृष्णस्य यशः नन्दगोपस्य गृहात् आरभ्य क्रमशः प्रसरत् अग्रे अग्रे गच्छति, तद्यथा गच्छति तद्वदेव एतद्दधि अपि विसरत् अस्ति, तादृशं प्रसरत् विसरत् दधि विस्तृतं सा माता क्षितौ ददर्श, भूमौ दृष्टवती। अग्रिमः श्लोकः। वेदमार्गपरिमार्गितं रुषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतिन्युलोकले दीयमाननवनीतमोतवे। वेदमार्गपरिमार्गितं रुषा त्वाम् अवीक्ष्य परिमार्गयन्ति असौ संददर्श सुकृतिनी उलूखले दीयमान नवनीतम् ओतवे। यशोदा कोपेन आगतवती अस्ति, पदविभागं न उक्तवान्। वेदमार्गपरिमार्गितं रुषा त्वाम् अवीक्ष्य परिमार्गयन्ती असौ संददर्श सुकृतिनी उलूखले दीयमान नवनीतम् ओतवे इति पदविभागः। यशोदा पाकशालायाः इदानीम् अत्र आगतवती अस्ति, शब्दं श्रुत्वा आगतवती, किं सञ्जातम् इति कुतूहलेन द्रष्टुम् आगतवती। किन्तु अत्र पश्यति दधि पतितमस्ति,
विसरत् अस्ति, अग्रे गच्छत् अस्ति, किन्तु कृष्णः न दृश्यते। कुत्र अस्ति कृष्णः इति सा अन्वेषणम् आरब्धवती, परिमार्गणम् अन्वेषणम् आरब्धवती अस्ति, परिमार्गयन्ती सा गतवती। कीदृशं कृष्णम् इति चेत् वेदमार्गपरिमार्गितं त्वां। भवान् कीदृशः इति चेत् वेदमार्गेण मुनिभिः परिमार्गितः। पूर्वं ये ऋषयः मुनयः सर्वेपि भगवतः कृष्णस्य मार्गणं कृतवन्तः, अन्वेषणं कृतवन्तः। कृष्णः कुत्र अस्ति इति अन्वेषणं कृत्वा कथमपि प्राप्तवन्तः। किन्तु कथं ते अन्वेषणं कृत्वा प्राप्तवन्तः इति चेत् वेदमार्गेण, वेदमाश्रित्य वेदाश्रयणेन कृष्णस्य पूजादिकं सर्वं कृत्वा अन्ततो गत्वा ते प्राप्तवन्तः। तादृशं भवन्तम् वेदमार्गपरिमार्गितं भवन्तं परिमार्गयन्ती असौ, अन्वेषयन्ति, अन्विष्यन्ति एषा यशोदा। किमर्थम् इति चेत् रुषा त्वाम् अवीक्ष्य, त्वाम् अवीक्ष्य आगतवती द्रष्टुं, किन्तु त्वं तत्र नासीः, अतः त्वाम् अवीक्ष्य, त्वाम् अदृष्ट्वा सा देवकी रुषा कोपेन त्वाम् अन्विष्यन्ति परिमार्गयन्ति अग्रे गतवती। अग्रे गत्वा सा च सुकृतिनी धन्या यशोदा, सुकृतिनी धन्या यशोदा उलूखले कृष्णं दृष्टवती। उलूखलमस्ति, उलूखलमध्ये कृष्णः तत्र दृष्टः आसीत्। उलूखले कृष्णं दृष्टवती। किं कुर्वन् आसीत् कृष्णः तदानीमिति चेत् दीयमानम् ओतवे नवनीतम्। कृष्णः किं कृतवान् आसीत् इति चेत् यदा सा दधिमथनं कुर्वती आसीत् तावता एव किञ्चित् नवनीतं निष्पन्नम् आसीत्। तद् नवनीतं सः हस्तेन स्वीकृत्य गत्वा तत्र उलूखलस्य समीपे तत्र ओतुः आसीत्। ओतुः बिडालः मार्जालः आसीत्। एषः नवनीतं तत्र नीत्वा ओतवे यच्छन् आसीत्, बिडालाय नवनीतं यच्छन् आसीत्। अतः ओतवे दीयमाननवनीतं, येन नवनीतं दीयमानमस्ति तादृशं कृष्णं यशोदा दृष्टवती। परिमार्गणस्य प्रसङ्गः आगतः किल। यशोदा कृष्णस्य परिमार्गणं कुर्वती अस्ति, अन्वेषणं कुर्वती अस्ति। तस्मात् कारणात् कविः पूर्वं भवतः अन्वेषणं कैः कृतम् इति तादृशम् एकं शब्दं योजितवान् अस्ति। वेदमार्गपरिमार्गितं, वेदमार्गेण अत्र कैः इति चेत् ऋषिभिः मुनिभिः कृतात्मभिः इति शब्दस्य अध्याहारः करणीयः। एतादृशैः वेदमार्गेण यः परिमार्गितः अन्विष्टः अस्ति तादृशः त्वं। त्वां वेदमार्गपरिमार्गितं त्वाम् अवीक्ष्य अदृष्ट्वा, यत्र सा क्षीरं पाययन्ती आसीत् कृष्णं परित्यज्य गतवती, तत्र तम् अवीक्ष्य अदृष्ट्वा रुषा कोपेन सा परिमार्गयन्ती अन्वेषणं कुर्वती असौ यशोदा सुकृतिनी। सुकृतिनी शब्दस्य धन्या इत्यर्थः। सुकृतिनी यशोदा त्वाम् उलूखले सन्ददर्श, उलूखले दृष्टवती अस्ति, दृष्टवती। किं कुर्वन्तम् इति चेत् ओतवे नवनीतं यच्छन्तम्, तो दीयमाननवनीतमोतवे, येन ओतवे नवनीतं दीयमानम् अस्ति तादृशं दीयमाननवनीतमोतवे, दीयमाननवनीतम् ओतवे नाम मार्जालाय नवनीतं यच्छन्तं कृष्णं सा तत्र दृष्टवती इति श्लोकस्य तात्पर्यम्। सन्ददर्श लिट्लकारः। सुकृतिनी इति शब्दः अस्ति।
सुकृती इति पुल्लिङ्गे, सुकृतिनी इति स्त्रीलिङ्गे। दीयमाननवनीतं, दीयमानं नवनीतं येन इति बहुव्रीहिसमासः करणीयः। दीयमाननवनीतं तादृशं कस्मै इति चेत् ओतवे। दीयमाननवनीतं कृष्णं सा ददर्श।